दण्डधरोद्विबाहुः चन्द्रो मृदात्मवरदः किरीटिश्रेयांसि मह्यं विदधातु देवः पदं समूढमस्य पागं सुरे महादेव्य मंडपे लक्ष्मीनारायणमावे रुद्रमावाहयामि स्थापयामि पूजयामि नाशया ओम नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरीताय सर्वदिक्षोभनकराय हुं फट् परब्रह्मणे परञ्ज्योतिषे नमो नमः सुदर्शनाय विद्महे महाज्वालाय धीमहि तन्नश्चक्रः प्रचोदयात् अस्मिन् मण्डले भुवनानि पश्यन्नो अग्निं दोतं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सुकृतयामि पूजयामि अभिमुखीकरोमि नमस्करोमि कुजध्यानं प्रवक्ष्यामि वारकग्रहेः गच्छ अधिदेवता